श्रीगुरुभ्यो नमः। नमस्सर्वेभ्यः। टीं प्रति सर्वेषां स्वागतम्। दिनमिदं चतुर्थं दिनं नवरात्रपर्वणि देव्याः चतुर्थं स्वरूपम् अद्य आराधयामः। अद्य देव्याः स्वरूपं भवति कूष्माण्डा इति। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा वरदास्तु मे। अनेन श्लोकेन कूष्माण्डायाः स्वरूपम् अवगन्तुं शक्नुमः। यस्याः देव्याः एकस्मिन् हस्ते अमृतकलशमस्ति, अपरस्मिंश्च हस्ते रक्तकलशं वर्तते, तादृशी देवी कूष्माण्डा मां पालयतु, सा मह्यं नित्यं शुभं तनोतु इति अनेन श्लोकेन प्रार्थयामः। तदेव च देव्याः स्वरूपं भवति। पूर्वतने दिने अर्थात् तृतीये दिने चन्द्रघण्टास्वरूपेण भगवती दुर्गा जतुकासुरस्य संहारं कृतवती, यः अन्धकारे प्रबलः आसीत्। तदनन्तरं सुकेशः इति नामकस्य असुरस्य द्वौ पुत्रौ भवतः, माली सुमाली इति। तौ द्वावपि ईश्वरमुद्दिश्य तपसः आचरणे रतौ भवतः। तयोः तपः तथा तीव्रं भवति येन तयोः शरीरं सूर्यवत् प्रकाशमयं दृश्यते। लोके किमिदं मत्तुल्यं कान्तिमयम् इति कुतूहलेन सूर्यदेवः तद्देशं समागच्छति। सूर्यस्य तु तापः अत्यन्तम् अधिकः भवति। सः तयोः स्थानं यदा आगच्छति, सूर्यस्य तापं सोढुम् अशक्तौ तौ द्वौ अपि मृतौ भवतः। स्वभक्तयोः मालिसुमालिनोः मरणं ज्ञात्वा परशिवः क्रुद्धः भवति। अतः परशिवः स्वस्य आयुधं त्रिशूलं सूर्यस्य उपरि क्षिपति। परमेश्वरस्य त्रिशूलं समागत्य सूर्यं नाशयत्येव। सूर्यस्य मरणं यदा जायते, समग्रेऽपि जगति अन्धकारः आवृतः भवति। तदानीं सूर्यस्य पिता कश्यपः स्वस्य पुत्रस्य मरणेन अत्यन्तं दुःखितः भवति। सः स्वयं परमेश्वरमेव शपति, यथा सः मदीयं पुत्रं नाशितवान् तथैव स्वकराभ्यामेव स्वपुत्रस्यापि संहारं करोतु, स्वपुत्रस्य नाशने कारणीभूतः भवतु इति शापं प्रयच्छति। प्रसङ्गम् इमं सर्वमपि अवलोक्य परमेश्वरः देवीं भगवतीं यदा प्रार्थयते, तदानीं देवी कूष्माण्डायाः स्वरूपं स्वीकरिष्यति। सा स्वयमेव प्रकाशरूपा सती स्वकीयेन अल्पेन तेजसा एकं कूष्माण्डं निर्माति। कूशब्दस्य अल्पमित्यर्थः, कूष्माशब्दस्य तेजः इत्यर्थः। अण्डशब्देन वर्तुलाकारकं किञ्चित् वस्तु, यथा इदानीं सूर्यं वयम् आकाशमण्डले पश्यामः, तादृशम् एकं सूर्यं स्वस्य वर्चसा निर्माति भगवती देवी। अतः देव्याः स्वरूपं कूष्माण्डा इत्युच्यते। सा स्वयमेव प्रकाशस्वरूपेण सूर्यस्य स्थाने तिष्ठन्ती समग्रस्य जगतः सञ्चारणे आनुकूल्यं कल्पयति। अतः सा देवी अद्य अस्मान् सर्वान् अनुगृह्णातु इति प्रार्थना। एतावता अन्यत्र कश्यपः स्वयं परशिवस्य कृते एव शापं दत्तवान्। अतः तां परिस्थितिम् अवलोकयितुं देवी तत्र समागच्छति। सा च यदा तत्र समायाति, कलशद्वयमानयति। एकस्मिन् कलशे रक्तं पूरयितुं कश्यपं वदति। कश्यपश्च स्वस्य शक्त्या पवित्रं रक्तम् एकस्मिन् कलशे पूरयति। समकाले एव अपरस्मिन् कलशे अमृतम् आविर्भवति। ततश्च देवी कश्यपं वदति, सूर्यदेवः मृतश्चेदपि पुनः अण्डात् समुद्भवति इति। एवं वरं प्राप्य पुनरपि सूर्यदेवः अदितेः गर्भाण्डात् आविर्भवति। मृतोऽपि अण्डादागतः सः मार्तण्डः पुनः सर्वैः आराधितः सन् स्वस्य कार्ये नियामितो भवति। अपरत्र देव्याः अनुग्रहात् मालिस्मालिनोः अपि पुनः जन्म लभ्यते। तौ सुकेशस्य गृहे जन्म प्राप्नुतः इति वरं दत्त्वा देवी अदृश्या भवति। एवं रूपेण कूष्माण्डा भगवती दुर्गा अद्य सर्वान् अस्मान् अनुगृह्णातु इति प्रार्थना। अद्यैव च देव्याः अन्यत् स्वरूपं भवति शैलजा इति। शैलजा शैलपुत्री इत्येतदुभयमपि पार्वत्याः एव
अन्यन्नाम। यदा महिषासुरस्य नाशः जगति जायते तदनन्तरं शुम्भः निशुम्भः इति द्वौ असुरौ समग्रमपि प्रपञ्चं स्वाधीने स्थापयितुम् इच्छतः। अतः तौ द्वावपि असुरगुरोः साक्ष्यं स्वीकृत्य तपसः आचरणं कृत्वा महद्वरं समुपलभ्य देवान् सर्वान् पीडयितुं प्रारम्भं कुरुतः। ताभ्यां शुम्भनिशुम्भाभ्यां पीडिताः देवाः पुनरपि देव्याः आश्रयं प्राप्य हिमवत्प्रान्तम् आगच्छन्ति। एवं हिमवत्प्रान्ते समागताः देवाः देव्याः प्रार्थनां कुर्वन्ति। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। एवं रूपेण अनेके मन्त्राः प्रसिद्धाः अपि अस्माभिः ज्ञायन्ते। तैः मन्त्रैः यदा देवी पार्वती सुपूजिता भवति सा गङ्गानद्याः सकाशात् बहिरागच्छति। तदीयं स्वरूपं शैलजास्वरूपं। सा च देवानाम् आर्तनादं शृण्वन्ती तेषां कृते अभयं प्रददाति। ततश्च तस्याः देव्याः कोशात् एका मूर्तिः बहिरागच्छति। कोशादुद्भूता सा कौशिकी मूर्तिः कृष्णवर्णीया भवति। अतः एव सा मूर्तिः कालिका इत्यपि पूज्यते। तादृशी कालिका मूर्तिः देव्याः पार्श्वे तिष्ठति। भगवती शैलजा देवानां कृते अभयं प्रयच्छन्ती तान् उद्दिश्य वदति। शुम्भनिशुम्भयोः संहारः सन्निहितः। भवन्तः चिन्ताक्रान्ताः मा भवन्तु इति अभयं प्रदाय तस्मात् देशात् अन्यत् स्थानं समागच्छति। एवं तादृशमपि स्वरूपम् अद्य अस्मान् सर्वान् त्रैशीष्ट इत्याशासे। अग्रिमं स्वरूपं श्वस्तनकथायां ज्ञास्यामः। धन्यवादः।